पञ्चषष्टितमः सर्गः चूडामणिप्रदानम्। ततः प्रस्रवणम् शैलम् ते गत्वा चित्रकाननम् प्रणम्य शिरसा रामम् लक्ष्मणम् च महाबलम् युवराजम् पुरस्कृत्य सुग्रीवमभिवाद्य च प्रवृत्तिमथ सीतायाः प्रवक्तुमुपचक्रमुः रावणान्तःपुरे रोधम् राक्षसीभिश्च तर्जनम् रामे समनुरागम् च यश्चायम् समयः कृतः एतदाख्यानिते सर्वे हरयो रामसन्निधौ वैदेहीमक्षताम् श्रुत्वा रामस्तूत्तरमब्रवीत् क्व सीता वर्तते देवी कथम् च मयि वर्तते एतन्मे सर्वमाख्यात वैदेहीम् प्रतिवानराः रामस्य गतितम् श्रुत्वा हरयो रामसन्निधौ चोदयन्ति हनूमन्तम् सीतावृन्तान्तकोदिवत् श्रुत्वा ते वचनम् तेषाम् हनुमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै ताम् दिशम् प्रति उवाच वाक्यम् वाक्यज्ञः सीताया दर्शनम् यथा समुद्रम् लङ्घयित्वाहम् शतयोजनमायतम् अगच्छम् जानकीम् सीताम् मार्गमाणो दिदृक्षया तत्र लङ्केति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे तत्र सीता मया दृष्टा रावणान्तःपुरे सती सन्न्यस्य त्वयि जीवन्ती राममनोरथम् दृष्टा मे राक्षसी मध्ये तर्जमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिः रक्षिता प्रमदावने दुःखमापद्यते देवी तव दुःखोचिता सती रावणान्तःपुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणीधरा दीना त्वयि चिन्तापरायणा अधश्चय्या विवर्णाङ्गी पद्मिनी वहिमागमे रावणाद् विनिवृत्तार्था मर्तव्यकृतनिश्चया देवी कथञ्चित् काकुत्स्थ त्वन्मना मार्गिता मया इक्ष्वाकुवंशविख्यातिम् शनैः कीर्तयता नघा सा मया नरशार्दूल विश्वासमुपपादिता ततः सम्भाषिता देवी सर्वमर्थम् च दर्शिता रामसुग्रीवसख्यम् च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिश्चास्यास्तथा त्वयि एवम् मया महाभागा दृष्टा जनकनन्दिनी उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषर्षभा अभिज्ञानम् च मे दत्तम् यथावृत्तम् तवान्तिके चित्रकूटे महाप्राज्ञ वायसम् प्रति राघव विज्ञाप्यश्च नरव्याघ्रो रामो वायुसुतत्वया अखिलेनेह यद्दृष्टम् इति मामाह जानकी अयम् चास्मै प्रदातव्यो यत्नात् सुपरिरक्षितः ब्रुवता वचनान्येवम् सुग्रीवस्योपशृण्वतः एष चूडामणि श्रीमान् मया सुपरिरक्षितः मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रनष्टे तिलके तम् किल स्मर्तुमर्हसि एष निर्यातितः श्रीमान् मया ते वारिसम्भवः एवम् दृष्ट्वा प्रमोदिष्ये व्यसने त्वामिवानघा जीवितम् धारयिष्यामि मासम् दशरथात्मजा ऊर्ध्वम् मासान्न जीवेयम् रक्षसाम् वशमागता इति मामब्रवीत् सीता कृशाङ्गी वरवर्णिनी रावणान्तःपुरे रुद्धा मृगीवोत्फुल्ललोचना एतदेव मयाख्यातम् सर्वम् राघव
यद्यथा सर्वथा सागरजले सन्तारः प्रविधीयताम् तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्चाभिज्ञानम् राघवाय प्रदाय देव्या चाख्यातम् सर्वमेवानुपूर्व्यात् वाचा सम्पूर्णम् वायुपुत्रशशंस इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24 सहस्रिकायां